गुणगणानां गुणैः सर्वैरुदीर्णं दोषवर्जितं ज्ञेयं गम्यं गुरुंश्चापि नत्वा सूत्रार्थ उच्यते। हरे नमः। ईक्षत्यधिकरणम् अवतरणिका भाष्यम्। अथ उक्त वक्ष्यमाण समन्वय उपपत्तये ब्रह्मणः अवाच्यत्वं निरस्यते। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति तैत्तरीयके। यद्वाचा अनभ्युदितं येन वागभ्युद्यते तदेव ब्रह्म तद्विद्धि नेदं यदिदमुपासते इति केनोपनिषदि च पठ्यते। तत्र संशयः अशब्दं शब्दवाच्यं वा ब्रह्म इति। अशब्दं शब्दवाच्यं वा ब्रह्म इति। श्रुतिस्वारस्यात् अशब्दं तत् अन्यथा स्वप्रकाशता हानात्। यतो अप्राप्य निवर्तन्ते वाचश्च मनसा सह अहञ्च अन्ये इमे देवाः तस्मै भगवते नमः श्रीमद्भागवतम् इति स्मृतेश्च इत्येवं प्राप्ते निराकर्तुम् आह। अवतरणिका भाष्ये इदानीम् एतदुच्यते। अथ उक्त वक्ष्यमाण समन्वय उपपत्तये ब्रह्मणः अवाच्यत्वं निरस्यते। ईक्षतेर्नाशब्दम् ओम् इत्यस्मिन् सूत्रे किं क्रियते इति चेत् एतावत्पर्यन्तं यदुक्तम् अस्ति पुनः वक्ष्यमाणं यद्वर्तते तस्य समन्वयः करणीयः। तादृशसमन्वयार्थम् अस्मिन् सूत्रे ब्रह्मणः शब्द अवाच्यत्वं निराक्रियते इत्युच्यते। अर्थात् वक्ष्यमाण इत्यस्य अर्थः कः? तत्र अवतरणिका भाष्यस्य टीकायाम् उक्तम् इत्यस्य ब्रह्मणः वेद्यत्वम् उक्तम् इति। अर्थात् ब्रह्मणः वेदैश्च सर्वैरहमेव वेद्यः इत्यादि स्मृतिभिः एवं श्रुतिभिश्च ब्रह्मणः वेद्यत्वम् उक्तम्। वेद्यत्वं नाम किम्? शब्दवाच्यत्वम्। तच्च शब्दवाच्यत्वं न युज्यते इति पूर्वपक्षं विधाय ब्रह्मणः शब्दवाच्यत्वम् अस्मिन् अधिकरणे समर्थ्यते इत्यर्थः। एतत् समीचीनम्। वक्ष्यमाणम् इत्यस्य अर्थः कः? वक्ष्यमाणं नाम उत्तरत्र अस्मिन्नेव ब्रह्मसूत्रे उत्तरत्र ओम आनन्दमयोऽभ्यासात् ओम इत्युच्यते। ओम प्राणस्तथानुगमात् ओम अतएव प्राणः ओम आकाशस्तल्लिङ्गात् ओम इत्यादीनि बहूनि सूत्राणि उपलभ्यन्ते। तत्र आकाशशब्दवाच्यत्वम् उच्यते, आनन्दमयशब्दवाच्यत्वम् उच्यते। एवं क्रमेण सकलशब्दसमन्वयः अस्मिन् समन्वयाध्याये क्रियते। एवञ्च आकाशशब्दवाच्यत्वं वा आनन्दमयशब्दवाच्यत्वं वा प्राणशब्दवाच्यत्वं वा यद् भगवतः उच्यते तत् न सङ्गच्छते इति अत्र पूर्वपक्षः क्रियते। तत्रापि शब्दसमन्वयः किल। तेन शब्देन अयं भगवान् परमात्मा विष्णुः वाच्यः इति उत्तरत्र उच्यते। एवञ्च वक्ष्यमाणेऽपि उत्तरत्रापि समन्वयः क्रियते। पूर्वं वेदवेद्यत्वम् उक्तम्। एवञ्च तत्सर्वं तदा सङ्गच्छते यदा ब्रह्मणः वाच्यत्वं सिद्ध्यति।
तदेव न सिद्ध्यति इति पूर्वपक्षं विधाय तस्य पुनः खण्डनम् अस्मिन् सूत्रे क्रियते। तदु उक्तम् अत्र अवतरणिका भाष्ये अत उक्षमाणसमन्वय उपपत्तये ब्रह्मणः अवाच्यत्वं निरस्यते इति। तत्र विषयवाक्यं किम्? यतो वाचो निवर्तन्ते अप्राप्यमनसा सह इति वर्तते। अवचनेनैव प्रोवाच यद्वाचा अनभ्युदितं येन वागभ्युद्यते यश्रोत्रेण न शृणोति येन श्रोत्रमिदं श्रुतम् इत्यादीनि वाक्यानि तत्र मध्वाचार्यैः अपि भाष्ये एतान्येव वाक्यानि तत्र उदाहृतानि वर्तन्ते। तदेव तैत्तरीयके वर्तते। यतो वाचो निवर्तन्ते अप्राप्यमनसा सह इति। यद्वाचा अनभ्युदितं येन वागभ्युद्यते तदेव यश्रोत्रेण न शृणोति येन श्रोत्रमिदं श्रुतं तदेव ब्रह्म तद्विद्धि नेदं यदिदमुपासते इति केनोपनिषदि च उक्तं वर्तते। अर्थात् अस्य अर्थः कः? यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति वर्तते। तत् अवतरणिका भाष्य टीकायाम् उक्तम् यतो वाचो निवर्तन्त इति श्रुतेः न अभिधया शब्दवृत्त्या भवितुं युक्तम्। एवञ्च श्रुतिः स्फुटतया श्रुतिरेव वक्ति यतो वाचो निवर्तन्ते इति। अस्य अर्थः कः? वाचा बोधितुं भगवन्तं विष्णुं न शक्यते इत्यर्थः। एवञ्च अभिधावृत्त्या भगवान् विष्णुः न बोधनीयः इत्यर्थः अस्माकम् उपलभ्यते। नाभिधया शब्दवृत्त्या भवितुं युक्तम्। अर्थात् शब्दस्य वृत्तयः सन्ति। शक्तिवृत्तिः, लक्षणावृत्तिः, तात्पर्यवृत्तिः, व्यञ्जनावृत्तिः इति चतस्रः वृत्तयः सन्ति इति शास्त्रज्ञाः वदन्ति। तत्र व्यञ्जनावृत्तिः इति काचित् नूतनां वृत्तिं स्वीकुर्वन्ति अलङ्कारशास्त्रीयाः। परन्तु तात्पर्यवृत्तिः वर्तते इति मीमांसकैः तात्पर्यवृत्तिरङ्गीक्रियते। शक्तिवृत्तिः, लक्षणावृत्तिः पुनः सर्वैरपि अङ्गीकृतम् अस्ति। एवञ्च गङ्गायां घोषः इति एकं वाक्यं स्वीकुर्मः तत्र सर्वासां वृत्तीनां समन्वयं कर्तुं शक्यते। गङ्गायां घोषः इत्यस्य वाक्यस्य अर्थः कः? गङ्गायाम् इत्यस्य गङ्गाप्रवाहः इत्यर्थः। एवञ्च सप्तम्यर्थः अधिकरणत्वम्। गङ्गाप्रवाहे घोषः, घोषः इत्यस्य आभीरपल्ली इत्यर्थः। अर्थात् गोपालकानां ग्रामः इत्यर्थः। एवञ्च प्रवाहमध्ये ग्रामस्य अस्तित्वं कथम्? प्रत्यक्षबाधः भवति। एवञ्च अत्र गङ्गापदस्य मुख्यार्थः भवति शक्तिवृत्त्या बोधितः अर्थः शक्यार्थः। शक्यार्थः, अभिधेयार्थः, मुख्यार्थः, प्रधानार्थः इत्येतत् सर्वं समानम्। अतः अभिधावृत्तिः, शक्तिवृत्तिः, वाच्यवृत्तिः, मुख्यवृत्तिः इत्येतदपि एकस्याः एव वृत्तेः नामानि सन्ति तावदेव। एवञ्च शक्तिवृत्त्या बोधितो अर्थः शक्यार्थः। वाच्यवृत्तिः इति यद्युच्यते तर्हि वाच्यवृत्त्या बोधितो अर्थः वाच्यार्थः। अत्र घटो वर्तते इत्यस्मिन् वाक्ये घटशब्देन घटरूपकम्बुग्रीवादिमान् पदार्थः उच्यते। एवञ्च घटशब्दस्य वाच्यार्थः घटः। एवञ्च तत्र अयं नियमो वर्तते यः कोऽपि शब्दः यङ्कमपि अर्थं बोधयितुं मध्ये पुनः काचित् वृत्तिः आवश्यकी इति वर्तते। एवञ्च अयं घटः अत्र घटो वर्तते इत्यत्र अथवा घटम् आनय इत्युक्ते
घटशब्दस्य घटः इत्यर्थः। अम् इति द्वितीयाविभक्तेः कर्मत्वम् अर्थः। एवञ्च घटम् आनय इत्यत्र घटशब्दस्य घटः कम्बुग्रीवादिमान् पदार्थः अर्थः। स च अर्थः केन बोधितः? एवञ्च यः कोऽपि शब्दः घट इति शब्दः यङ्कमपि अर्थं बोधयितुं घटरूपपदार्थं बोधयितुं कम्बुग्रीवादिमन्तं पदार्थं बोधयितुं काचित् मध्ये वृत्तिरावश्यकी। सा वृत्तिः वाच्यवृत्तिः, शक्तिवृत्तिः, मुख्यवृत्तिः, अभिधावृत्तिः इत्युच्यते। एवञ्च घट इति शब्दः शक्तिवृत्त्या घटरूपम् अर्थं बोधयति। एवञ्च घटरूपः अर्थः शक्यार्थः, अभिधेयार्थः, मुख्यार्थः, वाच्यवृत्त्या बोधितो अर्थः वाच्यार्थः इति उच्यते। एवञ्च घटरूपपदार्थः वाच्यार्थः भवति, घट इति शब्दः वाचको भवति। एवञ्च घटशब्दस्य वाचकत्वं घटरूपशब्देन बोधितस्य अर्थस्य वाच्यत्वम्, अनयोर्मध्ये कश्चन सम्बन्धो वर्तते, वाच्यवाचकभावसम्बन्धः इति वर्तते। एवञ्च एवमेव गङ्गायां घोषः इत्यत्रापि गङ्गाशब्देन प्रवाहः बोधितः। कया वृत्त्या? अभिधावृत्त्या। एवञ्च गङ्गा इति शब्दः वाचकः, तत्र वृत्तिः वाच्यवृत्तिः, अभिधावृत्तिः, शक्तिवृत्तिः। एवञ्च शक्तिवृत्त्या बोधितः प्रवाहः। एवञ्च प्रवाहः शक्यार्थः अथवा वाच्यार्थः अथवा मुख्यार्थः, अभिधेयार्थः इत्युच्यते। एवञ्च यदि गङ्गाशब्दस्य मुख्यार्थं वाच्यार्थं यदि स्वीकुर्मः, घोषः इत्यस्य आभीरपल्ली ग्रामः इति सामान्यतः अर्थं स्वीकुर्मः, ग्रामः इति भवति। एवञ्च घोषपदार्थः ग्रामः, तत्रापि घोष इति पदेन वाच्यवृत्त्या बोधितः अर्थः ग्रामः। एवञ्च पदार्थः पदार्थेन अन्वेति न पदार्थैकदेशेन इति व्युत्पत्तिवादे प्रथमतः एव एतदुक्तं वर्तते। एवञ्च सम्बन्धो नाम पदयोर्मध्ये सम्बन्धः न, किन्तु पदार्थयोर्मध्ये सम्बन्धः वक्तव्यः। एवञ्च गङ्गाशब्दार्थभूतस्य प्रवाहस्य घोषपदार्थस्य ग्रामस्य च सम्बन्धः तदेव अन्वयः वक्तुं न शक्यते। यतः गङ्गायाम् इत्यत्र सप्तम्यर्थः अधिकरणत्वम्। एवञ्च गङ्गायाम् इत्यस्य प्रवाहे घोषः इति उक्तं स्यात्। एवम् अन्वयं वक्तुं न शक्यते, यतः ग्रामस्य प्रवाहमध्ये अस्तित्वं प्रत्यक्षबाधितम्। एवञ्च प्रत्यक्षबाधो वर्तते। एवञ्च बाधाभावः योग्यता इत्युच्यते। यत्र बाधो भवति तर्हि योग्यता न भवति। एवञ्च अनेन वाक्येन शाब्दबोधः न जायते। यतः वाक्यं नाम किम्? आकाङ्क्षा योग्यता सन्निधियुक्त पदोच्चयः वाक्यम् इति उक्तम्। आकाङ्क्षा भवेत्, योग्यता भवेत्, सान्निध्यं भवेत्, तादृश पदोच्चयः पदसमूहः वाक्यं भवति। अत्र गङ्गायां घोषः इत्यस्य वाक्यत्वं न सिद्ध्यते, यतः गङ्गाप्रवाहे घोषस्य अस्तित्वं नास्ति। तयोर्पदार्थयोर्मध्ये सम्बन्धं वक्तुं न शक्यते। कुतः न शक्यते? अस्मात् इदं वाक्यं न भवति। कुतः इति चेत् अत्र आकाङ्क्षा वर्तते, योग्यता नास्ति। योग्यता नाम किम्? बाधाभावो योग्यता। एवञ्च अत्र बाधः वर्तते, प्रत्यक्षबाधः वर्तते। प्रत्यक्षरूपेण वयं पश्यामः, गङ्गायां ग्रामस्य अस्तित्वं न भवति कदापि। अतः प्रवाहे कथं वा ग्रामः भवितुमर्हति? अतः अत्र अन्वयानुपपत्तिः इत्युच्यते। एवञ्च यत्र अन्वयानुपपत्तिर्भवति तत्र लक्षणा स्वीकरणीया।
अतः अन्यां वृत्तिं स्वीकुर्मः। एवञ्च शक्तिवृत्त्या बोधितो यः प्रवाहः इति अर्थः वर्तते, तादृश अर्थं परित्यज्य अन्यार्थं स्वीकुर्मः। स एव अन्यार्थः लक्ष्यार्थः इत्युच्यते। एवञ्च गङ्गाशब्दस्यैव तटः इत्यर्थः। एवञ्च गङ्गाशब्दस्य प्रवाहः इति मुख्यार्थस्वीकारे अन्वयो न भवति। एवञ्च अन्वयानुपपत्तिर्वर्तते, अन्वयस्य अनुपपत्तिः वर्तते। अतः लक्षणावृत्तिं स्वीकृत्य गङ्गाशब्दस्य गङ्गातटे इत्यर्थः स्वीक्रियते अस्माभिः। एवञ्च गङ्गाशब्दः तटरूप अर्थं बोधयति। पुनः अयमेव न्यायः, यः कोऽपि शब्दः यङ्कमपि अर्थं बोधयितुं मध्ये काचित् वृत्तिरावश्यकी। अतः गङ्गाशब्दः तटरूपमर्थम् अत्र बोधयति। मध्ये का वृत्तिः? शक्तिवृत्तिर्न। शक्तिवृत्त्या अथवा वाच्यवृत्त्या प्रवाहरूपो अर्थः बोधितः। इदानीं तटरूपो अर्थः तयैव वृत्त्या बोधितुं न शक्यते। यतः कुतः न भवति? वाच्यवृत्त्यैव तट इत्यर्थोऽपि बोधनीयः इति चेत् शब्दबुद्धिकर्मणां विरम्यव्यापाराभावः इति मीमांसकानां न्यायः। शब्दबुद्धिकर्मणां विरम्यव्यापार अभावः इति। एकदा एकमेव अर्थं बोधयति शब्दः पुनः एकमर्थं बोधयित्वा पुनः अर्थान्तरं नैव बोधयति इति शब्दबुद्धिकर्मणां विरम्यव्यापाराभावः इति न्यायेन मीमांसकैः एवमुच्यते। अतः द्वितीयः अयं व्यापारः इदानीं मध्ये अवतरति। स तु व्यापारः लक्षणाव्यापारः। एवञ्च गङ्गाशब्दः लक्षणाव्यापारेण अथवा लक्षणया वृत्त्या, वृत्तिः व्यापारः इति अनर्थान्तरम्। एवञ्च गङ्गाशब्दः लक्षणया वृत्त्या तटरूपमर्थं बोधयति। अतः स तु तटरूपार्थः लक्ष्यार्थः। इदानीं गङ्गाशब्दः लक्षकः शब्दः, लक्ष्यार्थः। वाच्यवृत्त्या यदि बोध्यते तर्हि वाच्यार्थः शब्दः वाचको भवति। तद्वदेव लक्ष्यार्थः, लक्षणावृत्त्या बोधितो अर्थः लक्ष्यार्थः उच्यते। एवञ्च लक्ष्यार्थस्य स्वीकारः इदानीं प्रवाह गङ्गातटे घोषः इत्यर्थः अत्र भासते। तत्र सप्तमी विभक्तिर्वर्तते। सप्तमी विभक्त्यर्थः कः? अधिकरणत्वम् इत्युच्यते। अतः तयोर्मध्ये अधिकरणत्वस्य तटस्य च कश्चन सम्बन्धः भवेत्। एवञ्च तयोर्मध्ये पुनः पदार्थयोर्मध्ये उत्तरत्र विद्यमानपदार्थयोर्मध्ये च कश्चन सम्बन्धः बोधनीयः। स च सम्बन्धः केन बोध्यते इति चेत् तात्पर्यवृत्त्या बोध्यते इति उच्यते। अतः तात्पर्यवृत्तिः इति तृतीयां वृत्तिं स्वीकुर्वन्ति मीमांसकाः। घटम् आनय इत्युक्ते घटशब्दस्य घटः इत्यर्थः। अम् इत्यस्य कर्मत्वम् अर्थः। आनय शब्दस्य आनयनम् अर्थः। घटम् आनय इत्यत्र घटशब्दस्य घटः अर्थः, अम् इत्यस्य कर्मत्वम् अर्थः। घटशब्दार्थस्य घटस्य द्वितीया विभक्त्यर्थस्य अम् पदार्थस्य कर्मत्वस्य च कः सम्बन्धः? आदेयता सम्बन्धः। एवञ्च घटनिष्ठकर्मता, एवञ्च घटनिष्ठकर्मता निरूपकम् आनयनम् इति अर्थः भवति। एवञ्च तत्र घटनिष्ठकर्मता इत्यत्र निष्ठ इति आदेयता सम्बन्धः भवति। पुनः तादृशसम्बन्धं कः बोधयति इदानीम्? अतः तत्र वाच्यार्थो भवति घटः, अम् पदार्थस्य वाच्यार्थो भवति कर्मत्वम्। तत्र सम्बन्धं कः बोधयति? लक्षणावृत्त्या न। अतः तात्पर्यवृत्तिः इति काचित् तृतीया वृत्तिः अङ्गीकरणीया। एवञ्च घटनिष्ठकर्मता, कर्मता निरूपितम् आनयनम् इति शाब्दबोधः भवति इत्युच्यते। अतः
तात्पर्यवृत्तिरपि अङ्गीकरणीया इत्युच्यते। अनन्तरम् आलङ्कारिकैः पुनः एतदुच्यते। गङ्गायां घोषः इत्यत्रापि सप्तम्यर्थः अधिकरणत्वम् आश्रयत्वम् इति वर्तते। अधिकरणत्वस्य गङ्गापदार्थस्य तटस्य च तद्विषयक तद् तन्य अधिकरणम् अधिकरणनिरूपितम् ग्रामः इति भवति। तत्रापि तात्पर्यवृत्तेः आवश्यकता वर्तते। अनन्तरं पुनः एवमुच्यते। एवञ्च गङ्गातटे ग्रामः घोषः इति भवति। गङ्गायां घोषः इत्यत्र गङ्गातटे घोषः इति यद्युच्यते तर्हि येन केनचित् पुरुषेण तत्र ग्रामीणपुरुषम् उद्दिश्य पत्तनस्थपुरुषः उक्तवान्, तव ग्रामः कुत्र वर्तते इति पृष्टवान्। तदानीम् अयं ग्रामस्थः वदति गङ्गायां घोषः इति वदति। एवं कुतः वक्तव्यम्? गङ्गायां घोषस्य अस्तित्वं बाधितं किल। अतः स्फुटतया सः एवं कथ्यात्। कथं? गङ्गातीरे मम घोषः मम ग्रामः वर्तते इति वक्तव्यमासीत् सुलभतया। एवं शक्तिवृत्तिः लक्षणावृत्तिः पुनः तत्र सम्बन्धस्य स्वीकरणम् इत्यादिकं कुतः? स्फुटतया एवं वक्तुं शक्यते किल। गङ्गातीरे घोषः, कुत्र अस्ति तव ग्रामः? गङ्गातटे अस्माकं ग्रामः वर्तते इति वक्तुं शक्यते। परन्तु तथा न वदति सः। गङ्गायां घोषः इति प्रयोगं कृतवान्। कुतः एवं प्रयोगं करोति इति अस्माभिः चिन्तनीयं भवति। तस्य अयमभिप्रायो वर्तते। गङ्गातटे घोषः इति यदि सः वदति तदानीमपि पत्तनस्थपुरुषः एवं जानाति, ओहो अयं ग्रामः अत्यन्तं पावनभूतः पवित्रः इति ज्ञातुं शक्यते। अपि च शैत्यम् अस्मिन् ग्रामे वर्तते इत्यपि ज्ञातुं शक्यते। एवञ्च शैत्यवान् अयं ग्रामः इति अस्माकं ज्ञानं जायते यदा गङ्गातीरे घोषः इति कथनेनापि। परन्तु अयं ग्रामस्थः वदति तथा न, गङ्गायां घोषः इति प्रयुक्तवान्। कुतः इति चेत् अतिशैत्य अतिपावनत्वद्योतनाय गङ्गायां घोषः इत्येव उक्तवान्। गङ्गातीरे घोषः इति कथनेन यत् पावित्र्यं यत् शैत्यम् अवभासते अस्माकं मनसि, ततोपि अतिशयितरूपेण तत्र पावित्र्यं शैत्यं बोधयितुम् इच्छति सः ग्रामस्थः पुरुषः। अतः सः किं वदति? गङ्गायां घोषः इत्येव वदति। यतः अस्माभिरपि व्यवहारकाले एवमुच्यते, शीतं घर्मकालो वर्तते, अयि भो महोदय शीतलजलम् आनय इति ब्रूमः। सः जलं शीतलम् एव जलम् आनीतवान्। तदानीं वदति, किं शैत्यं वर्तते वा इति, शीतलं भवति वा इति। नैव, एतत् जलं न, एतत् ऐस् एव इति वदति। एवञ्च तेन किं ज्ञायते? एतत् जलं न, एतत् ऐस् इत्युच्यते चेत् तदानीम् अस्माकम् अत्यन्तं शीतम् इदं जलम् इति अस्माकं ज्ञायते। तद्वदेव सः वदति गङ्गायां घोषः, गङ्गाप्रवाहे एव अस्माकं घोषः वर्तते इति कथनेन तन्मनसि एतद्वर्तते, अतिशैत्य अतिपावनत्वम् अस्माकं द्योत्यते इति उच्यते। एवञ्च एतत् प्रयोजनं मनसि निधाय एवं वाक्यं प्रयुङ्क्ते स तु पुरुषः। एवञ्च एतादृशप्रयोजनस्य वाचकः कः? गङ्गाशब्दः। वृत्तिः कः? लक्षणावृत्तिः न। लक्षणावृत्त्या अयमर्थः अस्माकं न ज्ञायते। यतः शब्दबुद्धिकर्मणां विरम्यव्यापाराभावः इति न्यायो वर्तते। एवञ्च
वाच्यवृत्त्या प्रवाहरूपो अर्थः बोधितः, लक्षणया वृत्त्या तटरूपो अर्थः बोधितः। अतिशैत्य अतिपावनत्व बोधनार्थं काचित् अन्या वृत्तिः अत्र भवेत्, सा वृत्तिर्व्यञ्जनानाम शब्दस्यार्थादिकस्य च इति मुख्यार्थपादे तद्योगे रूढिरोतः प्रयोजनात् इति लक्षणाश तत्र लक्षणा शक्तिरर्पिता इत्युक्त्वा अनन्तरं लक्षणानन्तरम् अस्माभिः व्यञ्जना इति काचित् वृत्तिर्वर्तते, सा तुरीया वृत्तिर्भवति इत्युच्यते। तया वृत्त्या अतिशैत्य अतिपावनत्वरूप अर्थः अस्माकं ज्ञायते। एवञ्च स तु अर्थः व्यङ्ग्यार्थः। एवञ्च गङ्गाशब्दः इदानीं व्यञ्जको भवति। एवञ्च गङ्गाशब्दस्य व्यञ्जकत्वं वृत्तेः वृत्तिः अस्ति व्यञ्जना, बोधितः अर्थः व्यङ्ग्यार्थो भवति इति आलकारिकाणां सिद्धान्तः। परन्तु वेदान्तिभिः सा वृत्तिर्नाङ्गीक्रियते। लक्ष्य अतिशैत्य अतिपावनत्व विशिष्ट तटे एव अस्माकं लक्षणा स्वीक्रियते इत्युच्यते। अतः तत्र व्यञ्जनावृत्तिः तैः नाङ्गीकृता। लक्षणायामेव व्यञ्जनावृत्तेरपि अन्तर्भावं गणयन्ति ते वेदान्तिनः। एवञ्च अत्रापि इदानीं भगवतः तदेव उक्तम् इति श्रुतेः नाभिधया शब्दवृत्त्या भवितुं युक्तम्। एवञ्च अभिधावृत्त्या विष्णुः बोधितुं न शक्यते इति नास्माभिरुच्यते, यतो वाचो निवर्तन्ते इति श्रुतिरेव वदति। अतः वाचः निवर्तन्ते अर्थात् शब्दवृत्त्या अभिधया शब्दवृत्त्या भवितुं न युक्तम् इति उक्तम्। एवञ्चेत् शब्दवृत्त्या अनन्तरं पुनः लक्षणा इति काचित् वृत्तिः वर्तते। शक्यसम्बन्धो लक्षणा इति वर्तते। मुख्यार्थवादे तद्योगे रूढितोत प्रयोजनात् लक्षणा शक्तिरर्पिता इति वर्तते। मुख्यार्थवादे तद्योगे रूढितोत प्रयोजनात् लक्षणा शक्तिरर्पिता। द्वितीया वृत्तिर्भवेत् लक्षणा शक्तिरर्पिता इति वर्तते। अतः लक्षणैव तथा इति आक्षेपसङ्गत्यारभ्यते। एवञ्च लक्षणैव तस्य यतो वाचो निवर्तन्ते इति श्रुतेः अयमर्थः। अभिधावृत्त्या मुख्यवृत्त्या विष्णुः न बोध्यते, लक्षणावृत्त्या बोध्यते इत्यर्थः। एवञ्च तस्य लक्ष्यत्वं न शब्दवाच्यत्वम् इति। परन्तु अस्माभिरुक्तं वेदैश्च सर्वैरहमेव वेद्यः इति भगवान् एव उक्तवान्। वेदाः यत्पदम् आमनन्ति इति वर्तते। अतः शब्दवृत्त्या अर्थात् वाच्यवृत्त्या एव विष्णुः बोधितो वर्तते इति अस्माकं सिद्धान्तः। एवञ्च तद्भवितुं नार्हति, लक्षणावृत्त्या बोधयितुं शक्यते इति अद्वैतिनाम् आक्षेपो वर्तते। अतः अत्र आक्षेपसङ्गतिः अत्र वर्तते। कुत्र आक्षेपः क्रियते? वेदवेद्यत्वं कथम् इत्यत्र आक्षेपः अत्र प्रक्षिप्तः। एवञ्च आक्षेपिका सङ्गतिः अत्र अत उक्त इत्यादि तदेव भाष्ये उक्तम्। अत उक्तवक्ष्यमाणसमन्वयो भवते ब्रह्मणः अवाच्यत्वं निरस्यते इति उक्तम्। यतः इति यतो वाचो निवर्तन्ते इति उक्तम्। तस्य अर्थः कः इति चेत् वाचः वेदलक्षणाः गिरः अप्राप्य विषयमकृत्वा यतः ब्रह्मणः सकाशात् निवर्तन्ते इति अस्य यतो वाचो निवर्तन्ते इति श्रुतेः अयम् अर्थः। वेदरूपाः गिरः वाचः अप्राप्य विषयमकृत्वा अर्थात् बोधनम् अविधाय ब्रह्मणः सकाशात् निवर्तन्ते अर्थात् भगवतः विष्णोः
वेदवेद्यत्वं नास्ति इत्यर्थः। मनसा सहेति मनोऽपि यतो निवर्तते इत्यर्थः। मनसा सह इति वर्तते। मनसा सह इत्यस्य अर्थः कः? मनः अपि मनसः अपि अयं भगवान् विष्णुः विषयः न भवति। मनसापि हरे नमः। मनसापि येनं विष्णुं ज्ञातुं न शक्यते इत्यर्थः। अनन्तरं मनोऽपि निवर्तिते। पुनः अन्यद्वाक्यमपि वर्तते। यद्वाचा अनभ्युदितं येन वाग्गभ्युद्यते यच्छ्रोत्रेण न श्रोणोति येन श्रोत्रमिदं श्रुतम् इत्यादीनि वाक्यानि सन्ति। यद् ब्रह्म वाचा अनभ्युदितं येन वागभ्युद्यते प्रकाश्यते तद्ब्रह्म इत्यर्थः। अर्थात् ब्रह्मा वाचा अनभ्युदितं ब्रह्म इति यद्वर्तते तत् वाचा बोधितुं न शक्यम् लक्ष्यम् इति पूर्वपक्षवाक्यार्थः। शाखाचन्द्रन्यायेन कथञ्चित् भागलक्षणया लक्ष्यम् इति पूर्वपक्षवाक्यार्थः। पूर्वपक्षिणाम् अयम् अभिप्रायो वर्तते। एवं चेत् कथमपि ब्रह्म न बोध्यते वा इति चेत् वेदानां का गतिः भोः? वेदाः एव एनं वेदयन्ति वेदयन्तीति वेदाः इत्येव वेदशब्दस्य अर्थः। अतः वेदशब्दस्य अयमर्थो वर्तते। अतः वेदैः एव अयं बोधितः इत्यत्र संशयः एव नास्ति इति चेत् तदेव उच्यते शाखाचन्द्रन्यायेन कथञ्चित् भागलक्षणया लक्ष्यम् इति। एवञ्च कथञ्चित् तत्र लक्षणावृत्तिं स्वीकृत्य सः लक्ष्यो भवति न वाच्यो भवति इति पूर्वपक्षस्य अभिप्रायः। शाखाचन्द्रमसन्न्यायेन इति उच्यते। एवं यद्यपि अर्थात् तटस्थलक्षणया इत्यर्थः। शाखाचन्द्रन्यायेन कथञ्चित् भागलक्षणया लक्ष्यम् इति पूर्वपक्षवाक्यार्थः। तदेव उच्यते। तत्र पूर्वपक्षिणाम् अयम् अभिप्रायो वर्तते। विष्णुः लक्ष्यो भवति। विष्णुः लक्ष्यो भवति। वेदैः समस्तैरपि वेदैः विष्णुः लक्ष्यो भवति इति तेषां वादः। अर्थात् विष्णुरन्यः ब्रह्म अन्यत्। ब्रह्मणि अर्थात् द्विरूपं ब्रह्म तैरङ्गीक्रियते। निर्गुणं ब्रह्म सगुणं ब्रह्म इति। ईश्वरः शिवः विष्णुः ब्रह्म चतुर्मुख ब्रह्म एवं अन्येपि सन्ति। एते सर्वे सगुण ब्रह्म पदवाच्याः। निर्गुणं ब्रह्म इति वर्तते। नित्यं शुद्धं इति यद्वर्तते तत् निर्गुणं ब्रह्म भवति। अथातो ब्रह्मजिज्ञासा इत्यत्र कस्य ब्रह्मणः लक्षणम् इति विचार्य तैरुच्यते सगुणब्रह्मणः तत्र जिज्ञास्यत्वम् उच्यते इति। यतः निर्गुणब्रह्मणः जिज्ञास्यत्वमपि नास्ति। यतः नित्यशुद्धबुद्धमुक्तस्वभावः सः। तत्र धर्माः न भवन्ति, प्रतिपाद्यत्वम् अपि नास्ति तत्र। अतः निर्गुणब्रह्मणः लक्षणं वक्तुं न शक्यते। सगुणब्रह्मणः तत्र किं तद् लक्षणं? ब्रह्मविचारः। ब्रह्म अथातो ब्रह्मजिज्ञासा इत्यत्र ब्रह्मविषयकविचारः कर्तव्यः इत्युक्तं। तद्ब्रह्मणः किं लक्षणम् इत्युक्ते यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्पर्यन्त्यभिधं विदन्ति इति जगज्जन्मादिकारणत्वं ब्रह्मणः लक्षणम् इत्युक्तम्। अद्वैतिभिः एतदुच्यते
जगज्जन्मादिकारणत्वं लक्षणम् इति यदुक्तं तल्लक्षणं न निर्गुणब्रह्मणः किन्तु सगुणब्रह्मणः। सगुणब्रह्म इति वर्तते। विष्णुः भवतु नाम स तु सगुणं ब्रह्म। अतः सगुणब्रह्मणः लक्षणम् उच्यते। सगुणब्रह्मणः लक्षणं यदि उच्यते तर्हि निर्गुणब्रह्मणः विचारः कथं वा भवति? अथातो ब्रह्मजिज्ञासा इत्यत्र निर्गुणब्रह्म विचारणीयम् इत्युक्तम्। लक्षणं किम् इत्युक्ते सगुणब्रह्मणः लक्षणम् उच्यते। एवञ्च सगुणब्रह्मणः लक्षणं ज्ञात्वा निर्गुणब्रह्म कथं ज्ञायते अस्माकं तत्स्वरूपं कथं वा ज्ञायते इति चेत् तत्र उच्यते शाखाचन्द्रमथन्यायेन इति उक्तम्। अतः ब्रह्मणः लक्षणद्वयं वर्तते। तटस्थलक्षणं स्वरूपलक्षणम् इति लक्षणद्वयं वर्तते। सत्यं ज्ञानमनन्तं ब्रह्म इति ब्रह्मणः स्वरूपलक्षणं भवति। जगज्जन्मादिकारणत्वम् इति यद्लक्षणम् उक्तं तल्लक्षणं पुनः तटस्थलक्षणम् इत्युच्यते। तदेव उच्यते अत्र शाखाचन्द्रमथन्यायेन। यद्यपि प्रकृष्टप्रकाशश्चन्द्रः, चन्द्रस्य लक्षणं किम्? प्रकृष्टप्रकाशः एव चन्द्रः। परन्तु कश्चन्द्रः इति यः कोऽपि बालकः पृच्छति चेत् तदानीं पिता एवं चन्द्रं तत्र दृष्ट्वा अनन्तरं दर्शयति च स्वपुत्रं कथं? शाखाचन्द्रमथन्यायेन। अर्थात् वृक्षः भवति, तत्र शाखयोर्मध्ये चन्द्रः अवभासते। तदानीं पिता वदति पुत्रं प्रति शाखायां चन्द्रः इति। एवञ्च अनेन पुत्रस्य चन्द्रः कुत्र वर्तते इति ज्ञायते। एवञ्च शाखायां चन्द्रः भवति वा? न भवति। शाखा पुनः अन्या एव वर्तते। चन्द्रस्तु आकाशे वर्तते। शाखा पुनः वृक्षस्य शाखा अत्र भूमौ वर्तते। एवञ्च शाखाचन्द्रमसन्न्यायेन अर्थात् शाखायां चन्द्रः इति एतद् उपलक्षणम् इत्युच्यते। उपलक्षणम् इत्युच्यते। सर्वदा चन्द्रः शाखायामेव न भवति। अतः शाखावत्वं चन्द्रस्य लक्षणं न, असाधारणधर्मो लक्षणम् इत्यर्थः। एवञ्च उपलक्षणं भवति। इदानीं पुनः शाखयोर्मध्ये चन्द्रः दृष्टः। अतः शाखायां चन्द्रः इति कथनेनापि चन्द्रस्य ज्ञानं सम्पन्नं तस्य पुत्रस्य। अतः उपलक्षणविधया उपलक्षणम् इत्युच्यते। देवदत्तगृहं कुत्र वर्तते इति प्रश्ने तदानीं तत्र मार्गस्थपुरुषः वदति काकवत् देवदत्तगृहम् इति। तत्र पश्यतु, यत्र काकः उपविष्टो वर्तते तदेव गृहं देवदत्तस्य गृहम् इति उक्तवान्। काकवत् देवदत्तगृहम्। एवञ्च काकवत्वं देवदत्तगृहस्य लक्षणं न। तदानीं काकः तत्र उपविष्टः तत्प्रदर्श्य उक्तवान् काकवत् देवदत्तगृहम् इति। एवञ्च तदुपलक्षणम् इत्युच्यते। एवमेव भागलक्षणं तदेव उपलक्षणं भवति। तादृशशाखाचन्द्रन्यायेन कथञ्चित् भागलक्षणया लक्ष्यम् तद्वदेव एतद्द्वारा सगुणब्रह्मणः लक्षणमुक्त्वा तद्वारा पुनः निर्गुणब्रह्मणः ज्ञानम् अस्माकं जायते इत्युच्यते तैः। अतः अत्र कथञ्चित् भागलक्षणया लक्ष्यम् इति पूर्वपक्षो वाक्यार्थः। अस्माकं सिद्धान्ते कः अर्थः? यद्वा यथोवाचो निवर्तन्ते अप्राप्य मनसा सह इति वर्तते। सूक्ष्मरूपेण अत्र उच्यते। ईक्षते नाशब्दम् इत्यत्र तस्य खण्डनं तत्र कृतं वर्तते। एवञ्च अस्य वाक्यस्य अर्थः कः इति उत्तरत्र नैव आगच्छते। ईक्षते नाशब्दम् ओम् इत्यस्मिन् सूत्रे पुनः अवाच्यत्वस्य खण्डनं क्रियते। अत्र अर्थः कः भवति अस्माकं सिद्धान्तरीत्या इति प्रश्ने
यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति वर्तते। वाग् अगोचरत्वं मनसः अगोचरत्वम् अर्थात् तदुच्यते। सिद्धान्ते तु यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इत्यत्र स्वरूपगुणपारमलब्ध्वा इत्यर्थः। अर्थात् साकल्येन अवक्तृत्वम् अवाच्यत्वम् इत्यर्थः। साकल्येन अवक्तृत्वम् अवाच्यत्वम् एवञ्च साकल्येन अगोचरत्वम् मनसः अगोचरत्वम् नाम अप्राप्य मनसा सह इत्यस्य अर्थः। अर्थात् विष्णौ पुनः अनन्त कल्याणगुणाः सन्ति। अतः तादृशगुणवत्वेन पूर्णरूपेण ब्रह्मणः ज्ञानम् अस्माकं न जायते इति बुद्ध्या साकल्येन अवक्तृत्वम् अवाच्यत्वम्। यतो वाचो निवर्तन्ते इत्यस्य अर्थः कः? सम्पूर्णरूपेण भगवतः ये गुणाः सन्ति, ये धर्माः सन्ति, तद्वत्वेन पूर्णरूपेण तस्य वर्णनं कर्तुं शब्देन बोधितुं न शक्यते इत्यर्थः। यतः अनन्तगुणाः सन्ति, अनन्तगुणानामेव ज्ञानमस्माकं न विद्यते। एवञ्च अनन्तगुणवत्वेन धर्मवत्वेन तत्स्वरूपत्वेन पूर्णरूपेण भगवतः स्वरूपम् एवं वर्तते इति शब्देन प्रतिपादयितुं न शक्यते। अप्राप्य मनसा सह इत्यपि वर्तते। मनसा अपि अस्माकं यद् भौतिकं मनः वर्तते अथवा स्वरूपभूतं मनः वा भवतु, तेन मनसा भगवतः पूर्णपरिचयः अस्माकं न भवति। पूर्णरूपेण तादृश भगवद्ज्ञानं सम्पादयितुम् इदं मनः असमर्थं भवति। सामर्थ्यं नास्ति अस्य मनसः। यतः अस्माकं मनसः अपि मितिर्भवति। अतः भगवान् अस्ति अमितगुणोपपन्नः। अतः पूर्णरूपेण मनसापि वेदितुं न शक्यः सः। अतः अप्राप्य मनसा सह इति अत्र अस्माभिरुच्यते इति सिद्धान्ते। तदेव उच्यते यतो वाचो निवर्तन्ते अप्राप्य मनसा सह। तदेव अप्राप्य स्वरूपगुणपारम् अलब्ध्वा स्वरूपस्य तस्य स्वरूपस्य वा गुणस्य वा पारम् अन्त्यम् अलब्ध्वा निवर्तन्ते। पूर्णरूपेण शब्दैः बोधितुं न शक्यते इत्यर्थः। इदानीं लोकेऽपि बहूनां विचाराणां कृते शब्देन बोधितुं अनेके विचाराः शब्देन बोधितुं दुःशकाः भवन्ति लोकेऽपि। मया वारं वारं तत्र उच्यते। इदानीं लड्डुकां भक्षयामः, अनन्तरं हल्वा इति वर्तते, हल्वामपि भक्षयामः, अनन्तरं पुनः मैसूर् पाक् भवति, तदपि भक्षयामः। यः कोऽपि पृच्छति लड्डुकाभक्षणेन कः आनन्दः त्वया अनुभूतः? शब्दैः प्रपञ्चयतु। अनन्तरं हल्वभक्षणानन्तरं यश्च आनन्दः समुत्पन्नः तस्य आनन्दस्य स्वरूपं मां प्रति कथयतु। मैसूर् पाक् भक्षणानन्तरं कश्चन विलक्षणः आनन्दः अवश्यं समुत्पन्नः, आनन्दस्तु समुत्पन्नः, अन्यथा एकस्यैव भक्ष्यस्य भक्षणं भवेत्। बहूनां भक्ष्याणां भक्षणं कुतः? तत्र किञ्चित् वैलक्षण्यं भवेदेव, स्वरूपकृतवैलक्षण्यं न, भोगकृतवैलक्षण्यमपि तत्र भवेदेव। अतः तस्य भक्षणेन
योऽयम् आनन्दः उदेति तस्य उत्पन्नस्य आनन्दस्य स्वरूपं कीदृशं वर्तते शब्दैः निरुच्यताम् इति प्रश्ने कृते अस्माभिः एवं लड्डुका भवति तत्र अन्यद् भवति एवं भवति इति लड्डुका स्वरूपं ब्रूमः तन्न लड्डुका भक्षणानन्तरं यमानन्दं वयम् अनुभवामः तस्य आनन्दस्य स्वरूपं कीदृशं वर्तते एवञ्च बहूनां भक्ष्याणां खादनानन्तरं यदानन्दम् अनुभवामः आनन्दस्य विभिन्नस्वरूपं शब्दैः किं बोधितुं शक्यते वा नैव शक्यते अन्तिमतया अस्माभिः किं क्रियते लड्डुकाम् एकां लड्डुकां स्वीकृत्य तद्दत्वा भवान् एव खादयतु आनन्दः कः लभ्यते अनुभवतु नाम शब्देन बोधितुं न शक्यते इदानीमपि तथैव भवति द्वारकाधीशः वर्तते तं दृष्टवन्तः वयम् अनन्तरम् उडुपी कृष्णः वर्तते तिरुपति श्रीनिवासः वर्तते सर्वस्य दर्शनानन्तरं ओ वंडर्फुल मार्वलस् इत्यादिकमेव वक्तुं शक्यते तत्र विलक्षण आनन्दः अस्माभिरनुभूयते तस्य आनन्दस्य शब्दैः कथनं दुःशकं भवति अतः यतो वाचो निवर्तन्ते बालकानां कृते शिशूनां कृते यदि प्रश्नः क्रियते तदा अस्माभिरुच्यते अस्मिन् वयसि त्वया एतत् सर्वं न ज्ञायते अतः नाहं विवृणोमि इति बालकम् उद्दिश्य वयं ब्रूमः टीवीं दृष्ट्वा सः पश्यति किं तत् इति पृच्छति एतस्मिन् वयसि तव एतत् ज्ञानं न भवति तूष्णीमास्व इत्येव ब्रूमः एवञ्च तस्य बालकस्य मनसः तद् ग्रहीतुं सामर्थ्यं नास्ति इत्यर्थः एवमेव अस्माकं यन्मनः वर्तते तस्य मनसः भगवतः स्वरूपं यत् पूर्णरूपेण स्वरूपं वर्तते यथा ब्रह्मा जानाति वायुर्जानाति लक्ष्मीः जानाति अथवा शिवः जानाति तावत् रूपेण अस्माभिः ग्रहीतुं शक्यते वा न शक्यते अतः ब्रह्मादीनाम् इन्द्रादीनां पुरतः वयमपि शिशवः इव अतः अप्राप्य मनसा सह इति लक्ष्म्याः पुरतः ब्रह्मादयः शिशवः इव भवन्ति लक्ष्मीरपि न जानाति नरमापि पदाङ्गुलीलसन्नखदूराजदनन्त सद्गुणान् गणयेद्गणयञ्च नारतं परमान् कोऽस्य परो गुणान् वदेत् अनन्तगुणविशिष्टः हरिः विष्णुः वर्तते अतः नरमापि पदाङ्गुलीलसन् नखदूराजदनन्त सद्गुणान् परमात्मनः अङ्गुष्ठं यद्वर्तते तस्य नखः इति यद्वर्तते तत्र या धूलिर्वर्तते तद्धूलेः तद्धूलिषु विद्यमानान् गुणान् गणयितुं प्रवृत्ता वर्तते लक्ष्मीः इदानीमपि तद्गतगुणानां गणना न पूरिता असङ्ख्यगुणराशिः तत्रैव वर्तते तस्य तद्गुणानां गणनेऽपि असमर्था भवति इयं लक्ष्मीः एवञ्चेत् का गतिः ब्रह्मणः इन्द्रादीनाम् अस्माकं का गतिः अतः अप्राप्य मनसा सह मनसापि अस्माभिः ज्ञातुं नैव शक्यते इति सिद्धान्ते अर्थः एवञ्च एवं यद्वाचा इत्यत्रापि वाक्यार्थः नेदं यदिदम् उपासते यदिदं मनःप्रभृतिप्रतीकरूपम् एतच्च कारस्यागोचरत्वम् अग्रे स्फुटीकरिष्यते तदेव उक्तम् मनःप्रभृतिप्रतीकरूपम् एतच्च कारस्न्य अगोचरत्वम् मनसापि गोचरो न इत्यस्य अर्थः कः कारस्न्य अगोचरत्वम् कारस्न्यं नाम साकल्यम् साकल्येन अगोचरत्वम् अविषयत्वम् पूर्णरूपेण भगवत्स्वरूपम् इदमित्थं वर्तते इति वर्णयितुम् अस्माभिः न शक्यते अनुभवानन्तरमेव किञ्चिदिव ज्ञायते
तत्पूर्वं तत् अनन्तरं ज्ञातुं न शक्यते। अन्यथा इति शब्दप्रकाश्यताभ्युपगमे सति इत्यर्थः। तत्र किमुक्तम्? अवतरणिकाभाष्ये एतदुक्तम्। तद्विद्धि केनोपनिषद तत्र संशयः अशब्दं शब्दवाच्यं वा ब्रह्म इति। अर्थात् सः तत्र संशयः कः? ब्रह्म शब्दवाच्यं वा अवाच्यं वा इति संशयः। तत्र श्रुतिस्वारः स्यात् अशब्दं तत् यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इत्युक्तम्। अनन्तरं यद्वाचा अनभ्युदितम् इति यद्वाचा अनभ्युदितं येन वाग् अभ्युद्यते येन ब्रह्मणा एव विष्णुना एव वाक् अभ्युद्यते प्रकाशते इत्यर्थः। अर्थात् वेदाः भगवतैव प्रकाशिताः आरम्भे सृष्टिकाले पुनः साक्षात् हयग्रीवरूपं स्वीकृत्य भगवान् विष्णुरेव चतुर्मुखब्रह्माणम् उद्दिश्य वेदान् उज्जहार। अतः येन वाग् अभ्युद्यते वागेव वेदवागेव अभ्युद्यते प्रकाशं गता वाक् केन? ब्रह्मणा विष्णुना हयग्रीवरूपेण। अतः श्रुतिस्वारः स्यात् अशब्दं तत् इति तत्र उच्यते। तैः पूर्वपक्षः क्रियते। अशब्दं तत् अवाच्यं तत् कुतः अवाच्यत्वम् इति चेत् अन्यथा सप्रकाष्टाहानात् पूर्वपक्षयुक्तिः तत्र प्रदर्शनीया इति वर्तते। पूर्वपक्षः एवम् अशब्दम् अवाच्यम् इति पूर्वपक्षः। पूर्वपक्षस्य युक्तिः का वर्तते इति चेत् सप्रकाशताहानात् ब्रह्मणः सप्रकाशत्वं सर्वैरपि अङ्गीक्रियते। एवञ्च शब्दवाच्यत्वं यद्यङ्गीक्रियते तर्हि परप्रकाश्यत्वम् अङ्गीकृतं स्यात्, स्वप्रकाशत्व हानिर्भवति। अतः स्वप्रकाशता हानेः शब्दवाच्यत्वं नाङ्गीकरणीयम्। यदि शब्दवाच्यत्वं आम् इति यद्यङ्गीक्रियते तर्हि वेदवेद्यत्वं कथम्? वेदैश्च सर्वैरहमेव वेद्यः इति कथमुक्तवान्? तदपि असत् इत्यादिकं भवति। यतो अप्राप्य निवर्तन्ते वाचश्च मनसा सह अहञ्च अन्ये इमे देवाः तस्मै भगवते नमः इति उक्तम्। यतः अप्राप्य निवर्तन्ते वाचश्च मनसा सह वाचश्च यतः यस्मात् कारणात् सकाशात् निवर्तन्ते अप्राप्य निवर्तन्ते अहञ्च अन्ये इमे देवाः तस्मै भगवते नमः इति स्वयं रुद्रादयः तत्र एवं वदन्ति। तदेव उक्तं भागवते मैत्रेयवाक्यम् एतत् पुनः अर्थः प्राग्वतेव। अतः तत्र पूर्णरूपेण भगवतः ज्ञानम् अस्माकं समेषां न भवत्येव इति स्वयं मैत्रेयः वदति। अतः कथं वा शब्दवाच्यत्वम् अङ्गीक्रियते इति पूर्वपक्षः। अत्र भगवतः तथात्वम् उक्तं न तु निर्गुणस्य तेन श्रुतौ अपि एवमेव अर्थः। अत्र भगवतः तथात्वम् उक्तं न तु निर्गुणस्य इति तेन श्रुतौ अपि एवमेव अर्थः। पूर्वपक्षिणाम् अयम् अभिप्रायो वर्तते विष्णोः पुनः तथात्वम् उक्तं निर्गुणस्य तथा न इति तेषाम् अयम् आशयो वर्तते। अहञ्च अन्ये च इत्येतद् भगवतः तत्स्वरूपस्य वर्णनविषये तद्वक्तं, परन्तु एतत् पुनः अस्माभिः एवं वक्तुं शक्यते यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति निर्गुणब्रह्मणः विषये एतदुक्तं सगुणब्रह्मणः विषये एतन्नोक्तम् इति वक्तुं शक्यते वा इति चेत् तथा न, अस्माभिः तथा न उच्यते। अस्माकं मते निर्गुणं ब्रह्म सगुणं ब्रह्म इति ब्रह्मणि द्वैविध्यं नास्ति। अत्र भगवतः तथात्वम् उक्तं न तु निर्गुणस्य तदेव उच्यते। तत् यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति
विष्णुविषये एव सगुणब्रह्मा इति यदुच्यते भवता तस्मिन्नेव विषये अस्माभिः यतो वाचो निवर्तन्ते इत्युक्तम् न पुनः न तु निर्गुणस्य ब्रह्मणः विषये अतः निर्गुणब्रह्म इति अस्माकं मते नास्त्येव तेन श्रुतौ अपि एवमेव अर्थः अतः श्रुतेः अर्थः कः इति चेत् अतः श्रुतौ अपि यतो वाचो निवर्तन्ते इत्यत्र साकल्येन अवक्तृत्वम् अवाच्यत्वम् इत्यर्थः मनसः अप्राप्य मनसा सह इति मनसः साकल्येन अगोचरत्वम् अप्राप्यत्वम् इत्यर्थः स्वीकरणीयः इति अवतरणिकाभाष्ये एतत् सर्वम् उक्तम् पूर्वपक्षश्च एवं कृतः अतः तत्र यदि वाच्यत्वम् अङ्गीक्रियते तर्हि स्वप्रकाशत्व हानिर्भवति इति पूर्वपक्षस्य युक्तिः एवं चेत् तदुच्यते ईक्षतेः नाशब्दम् ऊम् इति सूत्रम् न अशब्दम् ब्रह्म अशब्दम् न अवाच्यम् न ब्रह्म वाच्यमेव इत्युच्यते कुतः ईक्षतेः ईक्षणीयत्वात् इति उच्यते तस्य अर्थः कः पुनः उत्तरत्र ब्रूमः वयम् हरये नमः